ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवते वार्ताळि वार्ताळि वाराहि वाराहि वराहमुखे वराहमुखे अन्धे अन्धिनि नमः रुन्दे रुन्दिनि नमः जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानं सर्वेषां सर्ववाक्सित्सक्षुर्मुखाकति जिह्वां स्तम्भनं कुरु कुरु शीघ्रं वाच्यं ऐं क्लौं तः तः दः दः हुं अश्रया फट् ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवते वार्ताळि वार्ताळि वाराहि वाराहि वराहमुखे वराहमुखे अन्धे अन्धिनि नमः रुन्दे रुन्दिनि नमः जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानं सर्वेषां सर्ववाक्सित्सक्षुर्मुखाकति जिह्वां स्तम्भनं कुरु कुरु शीघ्रं वाच्यं ऐं क्लौं तः तः दः दः हुं अश्रया फट् ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवते वार्ताळि वार्ताळि वाराहि वाराहि वराहमुखे वराहमुखे अन्धे अन्धिनि नमः रुन्दे रुन्दिनि नमः जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानं सर्वेषां सर्ववाक्सित्सक्षुर्मुखाकति जिह्वां स्तम्भनं कुरु कुरु शीघ्रं वाच्यं ऐं क्लौं तः तः दः दः हुं अश्रया फट् ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवते वार्ताळि वार्ताळि वाराहि वाराहि वराहमुखे वराहमुखे अन्धे अन्धिनि नमः रुन्दे रुन्दिनि नमः जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानं सर्वेषां सर्ववाक्सित्सक्षुर्मुखाकति जिह्वां स्तम्भनं कुरु कुरु शीघ्रं वाच्यं ऐं क्लौं तः तः दः दः हुं अश्रया फट् ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवते वार्ताळि वार्ताळि वाराहि वाराहि वराहमुखे वराहमुखे अन्धे अन्धिनि नमः रुन्दे रुन्दिनि नमः जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानं सर्वेषां सर्ववाक्सित्सक्षुर्मुखाकति जिह्वां स्तम्भनं कुरु कुरु शीघ्रं वाच्यं ऐं क्लौं तः तः दः दः हुं अश्रया फट् ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवते वार्ताळि वार्ताळि वाराहि वाराहि वराहमुखे वराहमुखे अन्धे अन्धिनि नमः रुन्दे रुन्दिनि नमः जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानं सर्वेषां सर्ववाक्सित्सक्षुर्मुखाकति जिह्वां स्तम्भनं कुरु कुरु शीघ्रं वाच्यं ऐं क्लौं तः तः दः दः हुं अश्रया फट् ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवते वार्ताळि वार्ताळि वाराहि वाराहि वराहमुखे वराहमुखे अन्धे अन्धिनि नमः रुन्दे रुन्दिनि नमः जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः
सर्वदुष्टप्रदुष्टानं सर्वेषां सर्ववाक्सित्सक्चोर्मुखाकती जिह्वां स्तम्भनं कुरु कुरु शीघ्रं वाच्यं ऐं क्लौं तः तः दः दः हुं अश्रेया फट् ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवती वार्ताळि वार्ताळि वाराहि वाराहि वराहमुखे वराहमुखे अन्धे अन्धिनि नमः रुन्धे रुन्धिनि नमः जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानं सर्वेषां सर्ववाक्सित्सक्चोर्मुखाकती जिह्वां स्तम्भनं कुरु कुरु शीघ्रं वाच्यं ऐं क्लौं तः तः दः दः हुं अश्रेया फट् ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवती वार्ताळि वार्ताळि वाराहि वाराहि वराहमुखे वराहमुखे अन्धे अन्धिनि नमः रुन्धे रुन्धिनि नमः जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानं सर्वेषां सर्ववाक्सित्सक्चोर्मुखाकती जिह्वां स्तम्भनं कुरु कुरु शीघ्रं वाच्यं ऐं क्लौं तः तः दः दः हुं अश्रेया फट् ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवती वार्ताळि वार्ताळि वाराहि वाराहि वराहमुखे वराहमुखे अन्धे अन्धिनि नमः रुन्धे रुन्धिनि नमः जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानं सर्वेषां सर्ववाक्सित्सक्चोर्मुखाकती जिह्वां स्तम्भनं कुरु कुरु शीघ्रं वाच्यं ऐं क्लौं तः तः दः दः हुं अश्रेया फट् ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवती वार्ताळि वार्ताळि वाराहि वाराहि वराहमुखे वराहमुखे अन्धे अन्धिनि नमः रुन्धे रुन्धिनि नमः जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानं सर्वेषां सर्ववाक्सित्सक्चोर्मुखाकती जिह्वां स्तम्भनं कुरु कुरु शीघ्रं वाच्यं ऐं क्लौं तः तः दः दः हुं अश्रेया फट् ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवती वार्ताळि वार्ताळि वाराहि वाराहि वराहमुखे वराहमुखे अन्धे अन्धिनि नमः रुन्धे रुन्धिनि नमः जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानं सर्वेषां सर्ववाक्सित्सक्चोर्मुखाकती जिह्वां स्तम्भनं कुरु कुरु शीघ्रं वाच्यं ऐं क्लौं तः तः दः दः हुं अश्रेया फट् ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवती वार्ताळि वार्ताळि वाराहि वाराहि वराहमुखे वराहमुखे अन्धे अन्धिनि नमः रुन्धे रुन्धिनि नमः जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानं सर्वेषां सर्ववाक्सित्सक्चोर्मुखाकती जिह्वां स्तम्भनं कुरु कुरु शीघ्रं वाच्यं ऐं क्लौं तः तः दः दः हुं अश्रेया फट् ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवती वार्ताळि वार्ताळि
वाराहि वाराहि वराहमुखे वराहमुखे अन्धे अन्धिनि नमः रुन्धे रुन्धिनि नमः जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानं सर्वेषां सर्ववाक्सित्सक्चोर्मुखाकति जिह्वां स्तम्भनं कुरु कुरु शीघ्रं वाच्यं ऐं क्लौं तः तः दः दः हुं अश्रेया फट् ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवति वार्ताळि वार्ताळि वाराहि वाराहि वराहमुखे वराहमुखे अन्धे अन्धिनि नमः रुन्धे रुन्धिनि नमः जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानं सर्वेषां सर्ववाक्सित्सक्चोर्मुखाकति जिह्वां स्तम्भनं कुरु कुरु शीघ्रं वाच्यं ऐं क्लौं तः तः दः दः हुं अश्रेया फट्